नमो नमः। नमः सर्वेभ्यः। मित्राणि भवतां सर्वेषां हार्दं हार्दं स्वागतम्। अधुना वयम् अभिज्ञानशाकुन्तलस्य 50 प्रश्नान् पश्यामः। वस्तुतः अत्र प्रमुखाः प्रश्नाः सन्ति, परीक्षायै उपयोगिनः प्रश्नाः वर्तन्ते। मया प्रयासः कृतः अस्ति, संस्कृतेन टङ्कणं कृत्वा प्रयासः कृतः वर्तते। कुत्रचित् अशुद्धम् अस्ति चेत् भवन्तः कमेण्ट् बाक्स् मध्ये सूचयन्तु, तस्य परिष्कारः भविष्यति। पुनः चलतु आरभामहे। के प्रश्नाः सन्ति, परीक्षायै कथम् उपयोगाय कल्पते अयं प्रयासः। तर्हि प्रथमः प्रश्नः अस्ति, अभिज्ञानशाकुन्तलस्य उपजीव्यं किम्? अत्र विकल्पचतुष्टयं वर्तते अभिज्ञानशाकुन्तलस्य उपजीव्यं किम् इति। तर्हि प्रथमः मत्स्यपुराणं, भागवतं, महाभारतं, रामायणं। तर्हि महाभारतं वर्तते अभिज्ञानशाकुन्तलस्य उपजीव्यं। तदनन्तरम् अभिज्ञानशाकुन्तलस्य रचयिता वर्तते। सरलः प्रश्नः अस्ति, कालिदासः, माघः, श्रीहर्षः, भारवी। तर्हि कालिदासः एव उत्तरं भवति। रचयिता अस्ति, कालिदासेन अभिज्ञानशाकुन्तलं नाटकं रचितं। नाटकेषु भरतवाक्यं कुत्र प्रयुज्यते? भरतवाक्यं यत् अस्ति, नान्दी तु आदौ भवति प्रस्तावनायां, परन्तु भरतवाक्यं कुत्र प्रयुज्यते, कुत्र तस्य प्रयोगः भवति? नाटकारम्भे, नाटकमध्ये, नाटकान्ते, पुनः सर्वेषु इति। तर्हि एतस्य उत्तरं भविष्यति नाटकान्ते, एतत् उत्तरं भवति। तदनु प्रश्नः वर्तते, अभिज्ञानशाकुन्तले कति अङ्काः वर्तन्ते? एवं सरलः प्रश्नः अपि कुत्रचित् आगच्छन्ति BEd एन्ट्रान्स् एग्जाम् मध्ये। तर्हि 7 अङ्कात्मकं नाटकमस्ति, 7 अङ्काः सन्ति। अभिज्ञानशाकुन्तले नायकः कः? माढव्यः, कण्वः, दुष्यन्तः, सारङ्गरवः। तर्हि अभिज्ञानशाकुन्तले नायकः वर्तते दुष्यन्तः। तदनु प्रश्नः आगच्छति, दुष्यन्तशकुन्तलयोः विवाहः केन विधिना सम्पन्नः? दुष्यन्तशकुन्तलयोः तत्र विवाहः 8धा विभज्यते। 8 विवाहः धर्मशास्त्रेषु परिगणिताः, परन्तु दुष्यन्तशकुन्तलयोः विवाहः केन विधिना? गान्धर्वेण विधिना अथवा गान्धर्वविधिना विवाहः सम्पन्नः आसीत्। शकुन्तलायाः पिता कः? शकुन्तलायाः पिता कः वर्तते? अत्र पिता विश्रवा, वसिष्ठः, विश्वामित्रः, दुर्वासा। तर्हि विश्वामित्रः तस्य पिता अस्ति, शकुन्तलायाः पिता। शकुन्तलायाः माता का? शकुन्तलायाः माता अप्सरा आसीत्, रम्भा, उर्वशी, अनसूया, मेनका। तर्हि मेनका वर्तते तस्याः माता, शकुन्तलायाः माता मेनका। दुष्यन्तस्य परिचारिका का? दुष्यन्तस्य परिचारिका इति प्रश्नः अस्ति। सानुमती, हंसपादिका, मधुकारिका, वसुमती। तर्हि मधुकरिका दुष्यन्तस्य परिचारिका वर्तते। शकुन्तलायाः पुत्रः कः? शकुन्तलायाः पुत्रः कः अस्ति? शकुन्तलायाः पुत्रः लक्ष्मणः, भरतः, माधव्यः, वसुमित्रः। तर्हि भरतः तस्य पुत्रः अस्ति, तस्य नाम सर्वदमनः। शकुन्तलायाः पुत्रः तस्य नाम सर्वदमनः अपि आसीत्, भरतः अपि तस्य नाम एव वर्तते। पुनः प्रश्नः आगच्छति, दुष्यन्तप्रदं शकुन्तलायाः अङ्गुलीयकं कुत्र स्खलितं? दुष्यन्तः शकुन्तलायाः कृते अङ्गुलीयकं मुद्रिकां दत्तवान्, सा मुद्रिका कुत्र स्खलिता, पतिता इति? मानसरोवरे, शचीतीर्थे, तमसातीरे, हरिद्वारे। तर्हि शचीतीर्थे अङ्गुलीयकं स्खलितम्। अभिज्ञानशाकुन्तले गुणः वर्तते। वस्तुतः बहुषु पुस्तकेषु प्रसादगुणः इति दत्तः अस्ति, अत्र बहूनां संशयः भवति, परन्तु शृङ्गाररसप्राधान्यः अस्ति, अतः माधुर्यरसः भवति। अभिज्ञानशाकुन्तले गुणः माधुर्यरसः भवति। यत्र नाम वस्तुतः अत्र प्रसादगुणः अपि अस्ति, ओजगुणस्य अपि पराक्रमता अपि दर्श्यते, परन्तु प्राधान्येन वयं पश्यामः चेत् माधुर्यगुणः इति बहूनां मतं वर्तते। तदनु प्रश्नः अस्ति, अभिज्ञानशाकुन्तले प्रधानः रसः कः? अङ्गीरसः। तत्र नाटके अङ्गीरसः शृङ्गारः वीर एव वा इति उच्यते। तर्हि अत्र अभिज्ञानशाकुन्तले अङ्गीरसः कः? प्रधानरसः शृङ्गाररसः अस्ति। अत्र सम्भोगशृङ्गारः अपि आदौ भवति, परन्तु यदा विच्छेदः भवति तस्मिन् समये विप्रलम्भस्य दर्शनं भवति, अतः अत्र शृङ्गाररसस्य प्रधानता वर्तते। राजशेखरः कतीनां कालिदासानां वर्णनं कृतवान्?
राजशेखरः कतीनां कालिदासानां, तर्हि त्रयाणां कालिदासानां वर्णनं कृतवान्। आपरितोषात् विदुषां न साधु मन्ये प्रयोगविज्ञानम् इति कः कथयति? तर्हि प्रस्तावनायाम् अयं श्लोकः वर्तते। नटी विदूषकः नटी सूत्रधारः सूतः दुष्यन्तः। तर्हि सूत्रधारस्य उक्तिः अस्ति, उक्तिविषये प्रश्नः भवति। आपरितोषाद् विदुषां न साधु मन्ये प्रयोगविज्ञानं, कस्य उक्तिः? वक्ता कः? सूत्रधारः। तदनु प्रश्नः अस्ति, अहोरागपरिवाहिनी गीतिः कस्यै उक्तम्? एषा उक्तिः कस्यै नाम कस्याः कृते प्रयुक्तमस्ति? शकुन्तलायै, हंसपादिकायै, प्रियंवदायै, वसुमत्यै। तर्हि हंसपादिकायै उक्तम्। राजा लक्ष्मणसिंहः अभिज्ञानशाकुन्तलस्य अनुवादं कदा अकरोत्? राजा लक्ष्मणसिंहः कदा अभिज्ञानशाकुन्तलस्य अनुवादं कृतवान्? 1863 तमे शतके अथवा अस्मिन् संवत्सरे राजा लक्ष्मणसिंहः अभिज्ञानशाकुन्तलस्य अनुवादं कृतवान्। अभिज्ञानशाकुन्तलस्य प्रथमाङ्के कतीनां छन्दसां प्रयोगः अभवत्? अभिज्ञानशाकुन्तलस्य प्रथमाङ्के कतीनां छन्दसां प्रयोगः अभवत्? 32, 24, 35, 26। तर्हि एतस्य उत्तरं भवति 24। एतत् सम्यक्। धर्मारण्यं स्यन्दनालोकभीतः मध्ये रिक्तस्थानमस्ति। कदाचित् श्लोकतः एवं प्रश्नः भवति। प्रमुखाः ये श्लोकाः सन्ति यथा ग्रीवाभङ्गाभिरामं सरसिजमनुविद्धम् अनाघ्रातं पुष्पं यास्यत्यद्य शकुन्तलेति हृदयं पुनः पातुं न प्रथमं व्यवस्यति जलम् अस्मान् साधु विचिन्त्य संयमधनान् शुश्रूषस्व गुरुन् कुरु प्रियसखिं। पुनः एकः अस्ति, अर्थो हि कन्या परकीया एव। एवं प्रमुखाः ये श्लोकाः सन्ति तेषां श्लोकानां कण्ठस्थीकरणं भवद्भिः कर्तव्यं। कदाचित् श्लोकस्य मध्यभागात् एवं प्रश्नः आगच्छति, तर्हि अत्र उत्तरं किं भवति? धर्मारण्यं प्रविशति गजस्यन्दना लोकभीतः इति एतस्य उत्तरं वर्तते। तदनु प्रश्नः भवति, पञ्चमाङ्कस्य नाम किं? तत्र शकुन्तलायाः शाकुन्तलनाटकस्य प्रत्येकम् अङ्कस्य एकमेकं नाम अस्ति। तर्हि पञ्चमाङ्कस्य नाम किं भवति? प्रत्याख्यानं वर्तते। तर्हि प्रत्याख्यानं नाम अत्र दुष्यन्तः शकुन्तलायाः प्रत्याख्यानं करोति। तर्हि तस्य अङ्कस्य नाम प्रत्याख्यानं। तदनु प्रश्नः अस्ति, सुभगसलिलावगाः श्लोके कः ऋतुः वर्णितः? तत्र प्रस्तावनायाः श्लोकः अस्ति सुभगसलिलावगाः। तर्हि तत्र ग्रीष्मऋतोः वर्णनं कृतं। ग्रीष्मऋतोः वर्णनं विद्यते। तदनु अथवा अनार्यः परदार्यव्यवहारः इति कः अब्रवीत्? कस्य उक्तिः अस्ति अथवा अनार्यः परदारव्यवहारः? दुष्यन्तः कथयति। तर्हि दुष्यन्तस्य उक्तिः वर्तते। ब्रह्मणः प्रथमा सृष्टिः का? ब्रह्मणः प्रथमा सृष्टिः का? जलं वर्तते। तत्र सृष्टिविषये अष्टानां मूर्तीनां विषये अपि उक्तमस्ति। तर्हि जलमयी सृष्टिः प्रथमा सृष्टिः वर्तते। एतस्य उत्तरम् एतत्। तदनु शकुन्तलायाः कयोः अङ्कयोः उपस्थितिः न भवति? उपस्थितिः कुत्र कुत्र न भवति इति। शकुन्तलायाः दर्शनं कुत्र कुत्र न भवति? द्वितीयषष्ठयोः अङ्कयोः उपस्थितिः न भवति। अभिज्ञानशाकुन्तलस्य प्रथमः जर्मन् अनुवादः कः अकरोत्? अनुवादम् इति भवति अत्र। तर्हि कः अकरोत्? विल्किन्स्, विलियम् जोन्स्, जार्ज् फास्टर् गेट्। तर्हि एतस्य जर्मन् अनुवादः जार्ज् फास्टर् कृतवान्। तदनु आहत्य कतीनाम् उपमानां प्रयोगः अभिज्ञानशाकुन्तले भवति? तर्हि 180 उपमानां प्रयोगः अभिज्ञानशाकुन्तले वर्तते। शकुन्तलायै कः शापम् अददात्? विश्रव, वसिष्ठः, विश्वामित्रः, दुर्वासः। दुर्वासः इति एकवचने अस्ति, दुर्वासः शब्दः। तर्हि दुर्वासः एव शापम् अददात्, अभिशापम् अददात् दुर्वासः। शकुन्तलायाः धर्मपिता कः? पश्यतु, शकुन्तलायाः जनकः तु विश्वामित्रः, परन्तु धर्मपिता पालितपिता कण्वः वर्तते। कण्वस्य आश्रमे एव शकुन्तला पालिता आसीत्। अभिज्ञानशाकुन्तले प्रस्तावनायाः अन्तिमं श्लोकं कः वदति?
सूत्रधारः एव कथयति। अन्तिमं श्लोकं तवास्मि गीतरागेण हारिणा प्रशभं हृतः एष राजेव दुष्यन्तः सारङ्गेणातिरंहस इति सूत्रधारः श्लोकं वदति। तदनु अभिज्ञानशाकुन्तलस्य मङ्गलाचरणम् अस्ति। आशीर्वादात्मकं वस्तुनिर्देशात्मकं नमस्कारात्मकं मिश्रितं। तर्हि एतस्य उत्तरं भवति आशीर्वादात्मकं। तदनु दुष्यन्तेन परित्यक्ता शकुन्तला कस्य आश्रमे न्यवसत्? मरीचेः, कण्वस्य, दुर्वाससः, विश्वामित्रस्य। तर्हि मरीचिमुनेः आश्रमे एव सः निवासं कृतवती शकुन्तला। यदा दुष्यन्तः परित्यक्तवान् शकुन्तलां तस्मिन् समये शकुन्तला मरीचिमुनेः आश्रमे एव निवासं कृतवती। कण्वशिष्याणाम् आगमनं कः सूचयति? वातायनः, करभकः, प्रतिहारी, सोमरातः। तर्हि वातायनः आगत्य कण्वशिष्याणाम् आगमनं सूचयति दुष्यन्तस्य कृते। महत्वात् श्रेष्ठः कः? महत्वात् श्रेष्ठः आत्मा वर्तते। आत्मा महत् अपेक्षा अपि श्रेष्ठः वर्तते इति उक्तं। दुष्यन्तस्य कति पत्न्यः आसन्? तर्हि दुष्यन्तस्य तिस्रः पत्न्यः आसन्। हंसपादिका, वसुमती, पुनः शकुन्तला इति तिस्रः पत्न्यः आसन्, स्त्रियः आसन्। दुष्यन्तः यस्य मृगस्य पश्चात् अधावत् सः वर्तते। तत्र ग्रीवाभङ्गाभिरामं मुहुरनुपतति इति श्लोके आगच्छति खलु। तर्हि दुष्यन्तः तस्य मृगस्य पश्चात् एव अधावत्। तर्हि तस्य नाम कृष्णसारः वर्तते। तदनु अभिज्ञानशाकुन्तले कति श्लोकाः वर्तन्ते? एवं प्रश्नः अपि भवति। 196 इति श्लोकाः सन्ति अभिज्ञानशाकुन्तले। धनमित्रव्यापारिणः वर्णनं कुत्र अस्ति? धनमित्रव्यापारी यः अस्ति तस्य वर्णनं कस्मिन् अङ्के कृतं? 7म अङ्के तस्य वर्णनं वर्तते। दुष्यन्तस्य प्रथमा पत्नी का? एषः प्रश्नः बहुवारं पृच्छ्यते। तर्हि दुष्यन्तस्य प्रथमा पत्नी वसुमती अस्ति इति बहुषु पुस्तकेषु लभ्यते। शकुन्तलया सह हस्तिनापुरं यावत् का गच्छति? हस्तिनापुरपर्यन्तं शकुन्तलया सह का गच्छति? गौतमी, मेनका, मधुकरिका, रुचिरा। तर्हि गौतमी गच्छति। तपस्विनी आसीत्, आश्रमस्य गौतमी गच्छति। चतुर्थे अङ्के कति श्लोकाः वर्तन्ते? 22 श्लोकाः चतुर्थ अङ्के वर्तन्ते। तदनन्तरम् अभिज्ञानशाकुन्तलस्य भरतवाक्ये किं छन्दः प्रयुक्तं? भरतवाक्यं तु नाटकान्ते भवति इति उक्तं। तर्हि छन्दः तत्र किमस्ति? रुचिरा छन्दः वर्तते। दानवराजः वृषपर्वा कः? दुष्यन्तस्य पिता, ययातेः पिता, पुरोः पिता, शर्मिष्ठायाः पिता। तर्हि शर्मिष्ठायाः पिता भवति दानवराजः वृषपर्वा। मास्म प्रतीपं गमः इत्यत्र प्रतीपम् इत्यस्य कः अर्थः? मास्म प्रतीपं गमः इत्यत्र प्रतीपम् इत्यस्य प्रतिकूलम् इत्यर्थः। शुश्रूषस्व गुरुन् कुरु प्रियसखीं वृत्तिं सपत्नीजने इति श्लोके मास्म प्रतीपं गमः इति अस्ति। अभिज्ञानशाकुन्तलस्य प्रथमम् आङ्ग्लानुवादं कः अकरोत्? आङ्ग्ल अनुवादम्, आङ्ग्लभाषया ट्रान्स्लेशन् कः अकरोत्? विलियम् जोन्स् कृतवान्। अभिज्ञानशाकुन्तलस्य प्रस्तावनायां कति श्लोकाः वर्तन्ते? अभिज्ञानशाकुन्तलस्य प्रस्तावनायां तत्र 5 श्लोकाः सन्ति। तदनु प्रश्नः गच्छति। मलिनीनद्याः तटे वर्तते। किं वर्तते मालिनीनद्याः तटे? गौतम्याः निवासः, मारीचिऋषेः आश्रमः, शकुन्तलायाः निवासः, कण्वस्य आश्रमः। एतत् सम्यक् भवति। कण्वस्य आश्रमः मालिनीनद्याः तटे एव वर्तते। सृष्टिः इत्यत्र कः प्रत्ययः अस्ति? सृष्टि इति पदे क्तिन् प्रत्ययः वर्तते। स्त्रियां क्तिन् इति भवति। तर्हि सृष्टि इत्यत्र प्रत्ययः कः? क्तिन् प्रत्ययः अस्ति। प्रथमाङ्के नटी कस्य ऋतोः वर्णनं करोति? प्रथमाङ्के नटी कस्य ऋतोः वर्णनं करोति? ग्रीष्मऋतोः वर्णनं करोति। सलिलावगाहः इति पदमस्ति। वामः कुलस्य आधयः। अत्र वामापदस्य कः अर्थः? मानसिकव्याधिः, मोक्षपीडा, रुजा। मानसिकव्याधिः एव वर्तते। आधयः वामा विपरीता इति अर्थः। तर्हि वामा नाम वामापदस्य अर्थः तत्र कूलस्य आधयः, वामाः आधयः भवन्ति। विपरीताः अपि कुत्रचित् वामाः नाम विपरीतम् आचरन्ति याः महिलाः ताः आधयः वर्तन्ते इति।
नान्द्यां शिवः कथं वर्णितः अष्टमूर्तिशिवः त्रिमूर्तिशिवः पञ्चमूर्तिशिवः महादेवः तर्हि अष्टमूर्तिशिवः तत्र वर्णितः अस्ति अष्टाभिः प्रत्यक्षाभिप्रपन्नः शिवः अस्मान् अवतु इति एवं प्रकारेण इमे प्रमुखाः प्रश्नाः परीक्षायै उपयोगिनः वर्तन्ते वयं स्वः इतोपि तत्र नोट्स् इम्पोर्टेण्ट् नोट्स् आलोचयामः प्रमुखा पंक्तिः का कस्य उक्तिः का अस्ति प्रमुखाः श्लोकाः के सन्ति तस्मिन् विषये वयम् आलोचयामः यथा भवतां परीक्षायै उपयोगः भविष्यति। अस्तु मित्राणि, वयं पुनर्मिलामः। जयतु भारतं, जयतु संस्कृतं। धन्यवादाः।